आबाल्या सत्कर्म दूरे पथि भ्राम्यन्नद्यविमूढधीः पुनरपि स्वाचारमार्गे रतः कृत्याकृत्यविवेकशून्यहृदयस्त्वत्पादमूलं श्रये श्रीमल्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु सत्कर्माणि किमाचरेयमथवा किं देवताराधनम् आत्मानात्मविवेचनं किमु करों किमु इत्यालोचनसक्त एव जृडधीः कालं नयामि प्रभो श्रीमल्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु किंवा स्वाश्रित तोषणा ये विविध क्लेशान सहेयानिषम किंवा तेरा भीकांक्रितम् प्रतिदिनम् संपादयेयम् धनम् किं ग्रंथान परिशीलये यमिति मे कालोवृत्थायत्यः श्रीमालोकागुरो मध्यमनसस्वक्योपदेशम् कुरु भार या जनको भ्रतुस् सर पित्रोस्म तूद प्रियसुृदु प्रभुर्वाथाव प्रविभ्य मोह जलध मज्जा देहात्म श्रीमलोकुरो मदीय मनसौ्योपदेश कुरु रथ्यापङ्कगकीटवद्भ्रमवशात् दुःखं सुखं भावयन् कान्तापत्यमुखे क्षणेन कृतिं स्वात्मानमाध्यायतः वैराग्यं किमुदेति शान्तमनसाभ्यायास लभ्यं मम श्रीमल्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु कामक्रोधमदादिदग्धहृदयाः प्रज्ञाविहीना अपि त्वत्पादाम्बुजसेवनेन विमलाः संसारपाथो निधिम् तीर्त्वा यान्ति ती सुखेन सौख्यपदवीं ज्ञानैकसाध्यायतः श्रीमल्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु आत्मानै यदि चेन्न वेत्सि सुकृतप्राप्ते नरत्वेऽधुना नूनं ते महति विनष्टिरिति हि ब्रूते श्रुतिः सत्यगीः आत्मप्रापकमार्गबोधरहितः कं वा शरण्यं भजे श्रीमल्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु संसारां बुधि

यद्ध्यानात् किल दुःखजालमखिलं दूरी भवेदञ्जसा यल्लाभादपरं सुखं किमपि नो लब्धव्यमास्ते विभो श्रीमल्लोकगुरो मदीयमनसः सौख्योपदेशं कुरु सत्यभ्रान्तिमनित्यदृश्य त्यक्वा सत्यचिदात्मक निजसुख नंदा निथा भूय प्रभो चो श्रीमलोकुरो मदीय मनसौ्योपदेश कुरु